ईश्वरा परमा कृष्ण सच्चिदानंद विग्रह अनादिरादिर्गोविन्द सर्वकारण कारणम् चिन्तामणि प्रकर सत्मसुकल्पवृक्ष लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्रशत संभ्रम सेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि वेणुं प्रणन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशे रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशम् गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरञ्जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्थासु कोटिशतवत्सरसम्प्रदम्यो वायोरकापि मनसो मुनिकुञ्जमानम् सोऽप्यस्ति यत्र परसीम्यविचिन्त्यतत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एको अव्यो रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डत्रयायनन्ता अण्डासरस्तपरमाणुत्रयान्तराक्षम् गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजा तथैव सम्प्राप्य रूपमहिमा सनयानभूषा सूत्रैर्यमेव निगमा प्रतिकैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयलोकप्रतिभाविताये साभिर्ययेव निजरूपतया कलापि गोलोकयेव निजगस्य अखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमा जनातुरितभक्तिविलोचनेन सदैव हृदयेषु विलोकयन्ति यं चामुसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तियुगलान्यमेन देशान् नानावतारमकरोतु भुवनेषु किन्तु कृष्णा स्वयं परमात्मानुमानयो गोविन्दमादिपुरुषं तमहं भजामि यस्या प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुधादिविभूतिबिम्बा सर्गं मनिष्ठलमनन्तशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि या हि यस्य जगदण्डयुगानि सूते
प्रतिफलं स्मरतं उपेत्य लीलायुतेन भुवनानि जयति अदृष्टं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनानि जगामि कलेश तस्य देवी महेश हरिदासु तेषु तेषु देवे प्रभावनितया वितस्तयेन गोविन्दमादिपुरुषं तमहं भजामि श्री प्रलक्षादनशक्तिरेखा सायेव यस्य भुवनानि विवर्ति दुर्गा वीक्षानुरूपमपि यस्य विशेषदेश गोविन्दमादिपुरुषं तमहं भजामि क्षीरं जगादपि विकारविशेषयोगा संज्ञातेनैकदा पृथक् अस्ति हेतु याचं युगामपि सदा समुपेक्षाय गोविन्दमादिपुरुषं तमहं भजामि दीपातिरेव यशान्तरमाप्युपेत्य दीपाय देवृतहेतु समानधर्मा यस्त्वमेव च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यकारणार्वजले भजति स्म योगा नित्यम् अनन्तजगदण्डतरोमकूपा आधारशक्तिम् अवलम्ब्य परं स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिष्ठमवलम्ब्य जीवन्ति गोमविलसा जगदण्डनाथा विष्णुर्महाकायस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि आस्वानितासु सकलेषु निजेषु तेजा धियं धियकटकरयति अभिसर्वशस्त्र ब्रह्माययेत जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं धुन्दाय कुम्भा वन्दे प्रणामगमयेत गणाधिराज विघ्नाद्रियन्तु आलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निमयि गगनम् अम्बुमरुतिश्च कालस्तथात्मनसिति जगत्त्रयानि यस्मात् भवन्ति विभवन्ति विशन्ति यञ्च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेत सविता सकलाग्रहाणां राजा समस्तसुरमूर्तिरशेषतेज यस्यैर्नभन्ति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मो अथवापनिषया श्रुतयस्तपान्ति ब्रह्मादिगीतपदगावलश्च जीवा यद्धा समात्रविवा प्रकटा प्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्तु इन्द्ररूपम् अथवेन्द्रं सहस्रकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्गति किञ्चिदलब्धि भाजम् गोविन्दमादिपुरुषं तमहं भजामि यन्कोदगामसजा प्रणयादिवीति वात्सल्यमोहगुरुगौरवसेव्यभावे सच्चिन्त्यदस्य सदृशं तन्मापुरेते गोविन्दमादिपुरुषं तमहं भजामि धिया कान्ता कान्ता परमपुरुषा कल्पतरो ध्रुवादो मे चिन्तामणि गणमयि तोयममृतं सदा गानं नाट्यं गमनमपि वन्दे प्रियसखी चिदानन्दं ज्योति परमपि तत् अचुर्यभिष सयत्राशीराभिषवति सुरभियशान्वा निमेषाद्यापो वा व्रजति नयत्रादि समया भजे द्वेतारीकं तमहमित गोलोकं चियं विरान्तस्य शान्ताक्षितिविरलाकरा कतिपये ईश्वरा परमकृष्णा सच्चिदानन्दविग्रह अनादिरादिगोविन्द सर्वकारणकारणम् ईश्वरा परमकृष्णा सच्चिदानन्दविग्रह अनादिरादिगोविन्द सर्वकारणकारणम् ईश्वरा परमकृष्णा सच्चिदानन्दविग्रह अनादिरादिगोविन्द सर्वकारणकारणम् हो जाएगा किसी में
Two. Hare Krishna. Hare Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Krishna Krishna, Hare Rama, Hare Rama, Rama Rama, Hare Hare.
Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare
Hare Hare
प्रभुपाद की Bro. मेरे को तो नहीं